श्रीमते रामानुजाय नमः। आदरणीय सर, अन्ये मम सुहृदः मित्राणि च। मम नाम रामचन्द्रः। अहं व्याकरणस्य शोधच्छात्रः। अहं पाठभ्रान्तयः तत्परिहारोपायाश्च इति विषये मम प्रस्तुतिं करिष्यामि। नाम्ना एव अत्र कः विषयः स्यात् इति भवन्तः अनुमातुं शक्नुवन्ति। पाठभ्रान्तयः अर्थात् पाठे दृष्टिगताः सन्देहाः, तेषां परिहारः कथं कर्तव्यः इति मम विषयः। अयं शीर्षकः। प्रप्रथमं पाठः कः भवति इति ज्ञातव्यः। पाठस्य मया त्रिधा वर्गीकरणं कृतं वर्तते। पाठः इत्यत्र पठ धातोः घञ् प्रत्यये सति व्याकरणे पाठः अयं शब्दः निष्पद्यते। तत्र पाठः अर्थात् यत्किमपि लिखितं स्यात् वयं पठितुं शक्नुयाम, सः पाठो भवति। सः पाठो भवति। अस्य त्रिधा वर्गीकरणं कृतं वर्तते। मूलपाठः। मूलपाठः सः भवति लेखकेन यत् स्वलेखन्या लिखितं, सः मूलपाठो भवति। यः वस्तुतः लेखकः तेन यत् लिखितं सः मूलपाठः। प्राचीनप्रतिः भवति। प्राचीनकाले यन्त्राणि न भवन्ति स्म, तदा नाम कंप्यूटर इत्यादिकानि यन्त्राणि न भवन्ति स्म। अतः अन्ये एव जनाः लिपिकाः इति कथ्यन्ते, ते लिखन्ति स्म। तस्य पाठस्य अनुकरणं कुर्वन्ति स्म। तत्र अनुकरण ये प्राचीनकाले सञ्जातम् अनुकरणं यत् तत् प्राचीनप्रतिः इति कथ्यते। तत्पश्चात् कालापेक्षया याः प्रतयः नवीनाः ताः नवीनप्रतिः इति कथयितुं शक्यते। अयं त्रिधा वर्गीकरणं कृतमस्ति सारल्याय। तत्र किञ्चित् अवगच्छामः मूलपाठस्य के लाभाः भवितुं शक्नुवन्ति। तथा भेदः, किन्तु यतोहि विषयवस्तु समानमेव भवति मूलपाठे प्रतिषु च। तत्र मूलपाठस्य के विशेषलाभाश्चेत् मया बिन्दुषु लिखितं वर्तते। लेखकस्य लिपिलेखनशैल्या अवबोधो भवति। लेखकस्य कीदृशी शैली वर्तते, सः ककारं कथं लिखति, इकारं कथं लिखति इत्यादिकस्य ज्ञानं भवति। तस्य विचारः अपि अवश्यमेव ज्ञायन्ते। तस्य वर्तनी विषयकनीतिर्ज्ञायते। वर्तनी अर्थात् मात्राः। मया अधुनैव उक्तं कथं मात्रा तत्र स्थापनं करोति इत्यादिकं। ग्रन्थसम्पादने मूलपाठ आदर्शरूपेण उपयोक्तुं शक्यते। यदि अस्माकं पार्श्वे यदा वयं कामपि पाण्डुलिपिं सम्पादयामः, तदा अस्माकं पार्श्वे यदि मूलपाठोऽपि उपलब्धो भवति, तदा वयं तत् आदर्शरूपेण ज्ञात्वा सम्पादनं कर्तुं शक्नुमः। लेखकस्य शब्दार्थविषयकप्रतिभायाः शुद्धं ज्ञानं भवति। सः कस्मिन् स्तरे वर्तते, कीदृशान् शब्दान् प्रयुङ्क्ते इत्यादिकं वयम् अनुमातुं शक्नुमः। मूलपाठेन सह अन्य उपलब्धपाठानां तुलनायां पाठभेदेषु जायमानानां लिपिः, वर्तनी, शब्दानां रूपान्तरे जायमाना प्रक्रिया इत्यादीनां ज्ञानं भवति। यदा वयं तुलनां कुर्मः तदा आदर्शरूपेण मूलपाठे भवति। तदा नाम सन्ध्या वर्तते चेत् अयमेव समीचीनं स्यात् इति वयं तत्र निष्कर्षे प्राप्तुं शक्नुमः। लेखनाधारवस्तुनः मषि, पृष्ठाङ्कनं, करगदाः, तिथिलेखनं, चित्राणि इत्यादिभिः बहूनाम् ऐतिहासिकवस्तूनां ज्ञानं भवति। लेखकेन तदा काले नाम कीदृशे आधारे लेखनं कृतम् इत्यादि वस्तुभिः वयम् अनुमातुं शक्नुमः यत् कियत् प्राचीनं वर्तते इत्यादिकम् अनुमातुं शक्यते। ते अनुमानेन बहवः विषयाः उपलब्धाः भवन्ति। अधुना वयं प्रमुखविषये आगच्छामः। पाठभ्रान्तिः तत्परिहारोपायाश्च इति मम शीर्षकः। तत्र प्रप्रथमं जानीमः पाठभ्रान्तिः नाम का। मया अत्र परिभाषा प्रदत्ता, स्वनिर्मिता परिभाषा प्रदत्ता। पाठः इति मया अधुनैव कथितः। भ्रान्तिः नाम का चेत् पाठे कमपि शब्दं, वाक्यं वा आधारं कृत्वा निश्चयात्मकज्ञानस्य अभाव एव पाठभ्रान्तिः कथ्यते। शब्दे सन्देहः, वाक्ये सन्देहः वा स्यात्, यदि वयं निष्कर्षे प्राप्तुम् असमर्थाः, सा एव पाठभ्रान्तिः कथ्यते। लेखको यत् कथयितुं वाञ्छति तस्य इदमित्थन्तया ज्ञानाभावः
पाठभ्रान्तिः। लेखकः एतदेव कथयितुम् इच्छति इति यदा निष्कर्षः न भवति सा पाठभ्रान्तिः कथ्यते। मया पाठभ्रान्तेः अपि वर्गीकरणं कृतं वर्तते। कीदृश्यः पाठभ्रान्तयो भवितुं शक्नुवन्ति इति। यथा शब्दविकारजा भ्रान्तिः, शब्दविकारेण भ्रान्तिः समुत्पद्यते। यथा कश्चन लेखकः रामः इति लिखितवान्, तस्य लिपिकः रामः एव लिखितुम् इष्टवान्, किन्तु लेखने काचन समस्या आगता, रायः इति वत् प्रतीयते चेत् तत्र भ्रान्तिः जायते। अन्यः यः पठति सः निश्चेतुं न शक्नोति रामः वर्तते रायः वर्तते वा। अन्यः कश्चन रायं दृष्टवान्, रामः इति न दृष्टवान्, तस्य पार्श्वे या प्रतिः आसीत् तत्र एवं किमपि आसीत्, तर्हि सः चिन्तितवान् राचः अपि भवितुं शक्नोति। पुनः सचः रुचः एवमेव भ्रान्तयः क्रमेण उत्पद्यन्ते। एवमेव शब्दविकारजायसा प्रमादजा, कदाचन ज्ञात्वा अपि प्रमादो भवति लेखकेन द्वारा, शीघ्रतया लिखति, एवमेव प्रमादाः भवन्ति। मनुष्याः एव किल लेखकाः अपि। अज्ञानजा, स प्रमादः नास्ति, तत्र लेखके एव नाम ज्ञानं न स्यात् चेत् सः अज्ञानेन शरवरः इत्यस्य सवरः इत्यादिकं भवितुं शक्नोति। लेखका हञ्जा, अर्थात् लेखकस्य अहं जा, अहंकारेण जाता भ्रान्तिः। लेखकः जानाति यत् लेखकः एतत् लिखितमिति, किन्तु लिपिकारः कथयति एतत् भवितुमेव न शक्नोति, एतदेव अस्ति इति स्वस्य अहंकारेण जायमाना भ्रान्तिः लेखका हञ्जा इति कथ्यते। तस्यैव उदाहरणस्य लघुसूचिः मया प्रदत्ता। यथा संभावना, भ्रान्तिः कुत्र कुत्र सम्भूयते इति। संभावना भवति क इत्यत्र संभावना भवति अलन्ते। पुनः कश्चन ख लिखितवान् चेत् अत्र तु संयुक्तः ख अस्ति, किन्तु भिन्नतया अपि लिख्यते र व इत्यपि भवति, तत्र सन्देहः भवति। र व स्यात्, स्व स्यात्, ग इत्यस्य रा इति भ्रान्तिः भवति, ज इत्यस्य ज्ञ इति भ्रान्तिः भवति, न इत्यस्य त भ्रान्तिः भवति, प इत्यस्य य ये इत्यादिकाः भ्रान्तयो भवितुं शक्नुवन्ति। एवमेव शब्दपाठभ्रान्ति लघुसूचिः। प्रभाव इत्यस्य प्रसवः, स्तवनम् इत्यस्य सूचनं, यच्च इत्यस्य यथा भवितुं शक्नोति, च थ इव प्रतीयते, अत्र सन्देहः भवितुं शक्नोति लेखके। प्रत्यक्षतोऽवगम्य, प्रत्यक्षबोधगम्य इति भवितुं शक्नोति। नवाम् इत्यस्य तथा, न च इत्यस्य तव, तदा इत्यस्य तथा इत्यादिकाः भ्रान्तयो भवन्ति। यद्यपि एतत् बालकवत् विषयः प्रतीयते, यतोहि अधुना काले अस्माकं पार्श्वे सङ्गणकयन्त्रम् अस्ति, तस्मात्, किन्तु यदा हस्तलेखः प्राप्यते तत्र सन्देहाः सम्भाव्यन्ते एताः भ्रान्तयः। अधुना आगच्छामः परिहारोपायः कः। भ्रान्तिः अस्माभिः ज्ञाता, एतेषां परिहारः कथं भवितुं शक्नोति चेत् मया द्विधा परिहारोपायाः वर्णिताः, प्रागुपायौ पश्चादुपायाश्च। प्रागुपायौ इत्यत्र द्वे समानानि स्तः स्पष्टतया लेखनं, लेखकस्य पाठभ्रान्तिं प्रति सचेतता। नाम लेखकः प्रागेव स्पष्टतया लिखति चेत् न कापि भ्रान्तिः जायते। न लेखकः एतदपि जानीयात् यत् मया सचेतेन भाव्यं, यदि अहं किमपि त्रुटिं करिष्यामि चेत् पश्चात् समस्याः आयाति इति ज्ञात्वा पूर्वमेव सचेतो भवति चेत् तादृशाः समस्याः न भवितुं शक्नुवन्ति। पुनः पश्चादुपायाः, अधुना लेखकेन लिखितं, ग्रन्थः सम्पादितः, कालान्तरे तत्र सन्देहो भवति, लेखकः उपलब्धः नास्ति चेत् तत्र किं कर्तव्यं चेत् पाठालोचनम् एव अस्माकं पार्श्वे उपायः वर्तते। पाठालोचनेन एव वयं निष्कर्षे प्राप्तुं शक्नुमः। पाठालोचनं त्रिधा भवति। स्वैच्छिकपाठनिर्धारणसिद्धान्तः, तुलनात्मकपाठनिर्धारणसिद्धान्तः, शास्त्रीयपाठनिर्धारणसिद्धान्तः। त्रयः सिद्धान्ताः सन्ति। त्रयः सिद्धान्तानाम् आधारेण वयं पाठालोचनं कर्तुं शक्नुमः। जानीमः स्वैच्छिकपाठनिर्धारणसिद्धान्तः कः भवति चेत्, स्वैच्छिकपाठनिर्धारणसिद्धान्ते यः सम्पादकः भवति सः निरङ्कुशो भवति। तस्य पार्श्वे कश्चन एका प्रतिः प्राप्ता, तत्र यत्र कुत्रापि सन्देहः आगतश्चेत् लेखकः स्वमत्या यथा ज्ञानं स्वस्य ज्ञानानुसारं किमपि परिवर्तयति, तस्य पार्श्वे न कोऽपि आधारः भवति।
कश्चन यदि पृच्छेत् किमर्थम् एवं परिवर्तनं कृतं चेत् सः कथयति एवमेव मया अनुकूलः ज्ञातः तस्मात् मया एवं परिवर्तनं कृतं, सः निरङ्कुशो भवति। तस्मात् अस्मिन् सिद्धान्ते न तथा प्रामाणिकता भवति। द्वितीयः सिद्धान्तोऽस्ति तुलनात्मकपाठनिर्धारणसिद्धान्तः। अत्र यद्यपि अत्रापि निरङ्कुशता भवति एव, तथापि कश्चन विशेष आधारः प्राप्यते। लेखकस्य पार्श्वे एका एव प्रति न द्वे प्रति अथवा तिस्रः प्रतयः प्राप्ताश्चेत् तत्र तासु प्रतिषु सः स्वविवेकेन किमपि निर्धारणं कृत्वा लिखति। तस्य पार्श्वे कश्चन आधारो भवति यत् अत्रापि एवं लिखितं तस्मात् मया एवं कृतम् इति। अन्यः कश्चन आधारो न भवति, यद्यपि अत्रापि निरङ्कुशता तादृशा एव। तस्मात् अस्मिन् सिद्धान्तेपि न तथा प्रामाणिकता। अपेक्षाकृता तु स्वैच्छिकपाठनिर्धारणात् तु समीचीनमेव, किन्तु न तथा प्रामाणिकता। अधुना आयाति अस्माकं पार्श्वे शास्त्रीयपाठनिर्धारणसिद्धान्तः इति। यदि अस्य सिद्धान्तस्य अनुसारम् अस्माभिः सम्पादनं विधीयते चेत् तत्र प्रामाणिकता अपेक्षाकृता बहु भवति। कीदृशः भवति पाठनिर्धारणसिद्धान्तश्चेत् अहं बिन्दुषु अस्य व्याख्यां करोमि। पाठालोचनप्रक्रिया। प्रप्रथमं कस्मिन् ग्रन्थे पाठालोचनं कर्तव्यं, कस्य ग्रन्थस्य सम्पादनं कर्तव्यम् इति निश्चयः कर्तव्यः। तदेव ग्रन्थनिर्धारणम् इति कथ्यते। अस्मिन् ग्रन्थे अहं सम्पादनं करोमि। तत्पश्चात् प्रतीनां सङ्ग्रहः कर्तव्यः। कश्चन एका प्रतिः प्राप्ता चेत्, यथा गुरुभ्यः कथितं, गुरुणा कथितं यत् यदि एका एव प्रतिः वर्तते चेत् तत्र अस्माभिः शोधकार्यं कर्तुं न शक्यते। तिस्रः प्रतयः अपेक्षिताः। तथैव यावत्यः अपि प्रतयः प्राप्तुं शक्यन्ते तासां सङ्ग्रहः प्रथमं कर्तव्यः। तत्पश्चात् प्रतीनां कालनिर्धारणं, का प्रतिः कस्मिन् काले लिखिता इति निर्णयः कर्तव्यः। तदनुसारमेव यथाक्रमं स्थापयितव्यः। कालक्रमेण वंशवृक्षनिर्माणं, वंशवृक्षः अर्थात् न तथा साक्षात् वृक्षः, किन्तु क्रमानुसारं स्थाप्यते चेत् कस्मिन् काले केन लेखकेन तत्र वर्गीकरणं क्रियते, तदा वंश इव वृक्षस्य आकृतिः आयाति। वंशवृक्षनिर्माणं कालक्रमानुसारं। तत्पश्चात् तुलना। यदा सामग्र्यः उपलब्धाः सञ्जाताः तत्पश्चात् वयं तुलनां कुर्मः। तुलनायापि सिद्धान्ताः भवन्ति। ईदृशी समस्या आयाति चेत् कस्य सिद्धान्तस्य अनुसारं निष्कर्षे प्राप्तव्यः। तुलनायाः ये ये सिद्धान्ताः सन्ति तत्र आधारं कृत्वा अस्माभिः तुलना कर्तव्या। तदनु निर्णयः आयाति। तुलना पश्चात् यः निर्णयः आयाति सः अपेक्षाकृता प्रामाणिको भवति। सः प्रामाणिका प्रतिः कथ्यते पश्चात्। तत्र एकः एव जनः भवेत् इति न भवति। सः ये तत्र विशेषज्ञाः सन्ति तान् दर्शयति, तेषामपि समर्थनं प्राप्नोति, तत्पश्चात् तस्य प्रामाणिकता इतोपि उत्कृष्टा भवति। अत्र यः पाठालोचकः भवति, यः सम्पादकः भवति, सः कीदृशः स्यात् इत्यत्र मया बिन्दुषु लिखितमस्ति। यः कश्चन अपि आगत्य पाठालोचनं कर्तुं न शक्नोति, यतोहि अत्र मया या प्रक्रिया कथिता अस्ति सा प्रक्रिया तु कश्चन अपि कर्तुं शक्नोति। व्याकरणस्य छात्रः गत्वा साहित्ये कर्तुं शक्नोति, साहित्यस्य गत्वा प्राकृतभाषायां कर्तुं शक्नोति। यदि तथा भवति चेत् न तथा प्रामाणिकता आयाति। अतः पाठालोचकः कीदृशः भवेत् इति मया गुणाः कथिताः अस्ति। तेनैव पाठालोचनं कर्तव्यं। शास्त्रीयविषयाणां वेत्ता, यस्मिन् विषये यस्मिन् शास्त्रे पाण्डुलिपिः प्राप्यते तस्य विषयस्य ज्ञाता स्यात् पाठालोचकः। भाषायां व्याकरणे च कुशलः स्यात्। यस्यां भाषायां लिखितं वर्तते तस्यां भाषायां सः समीचीनः स्यात्, कुशलः स्यात्, प्रवीणः स्यात् व्याकरणे च। तस्याः भाषायाः व्याकरणस्य ज्ञानमपि स्यात्। पदप्रयोगे निपुणः स्यात्, पदानां ज्ञाने प्रयोगे च। अप्रमादी, सः प्रमादी न स्यात्, धीरः स्यात्। कश्चन सन्देहः आगतश्चेत्
झटिति निर्णयं कृत्वा किमपि लिखति चेत् न तथा प्रामाणिकता भवति। धैर्यतया सह किं स्यात् इति विचार्य ये विशेषज्ञाः सन्ति तान् पृष्ट्वा तदनु निर्णयं कुर्यात्, अप्रमादी स्यात् चेत् सः सम्पादितो ग्रन्थः प्रामाणिको भवति। अधुना निष्कर्षे आयामि। न तथा किमपि कथितव्यम् अस्ति, निष्कर्षे लिखितमेव अस्ति, पाठकानां शास्त्रेषु विश्वासः प्रगाढो भवेत् इत्यस्मै पाठानां सन्देहराहित्यम् अपरिहार्यं भवति। सन्देहः न स्यात् पाठेषु। सन्ति च अस्माकं संस्कृतवाङ्मये विविधाः सम्पादिता असम्पादिताश्च पाण्डुलिपयः। यदि तासां सम्पादनं सफलं सप्रभावं च भवेत् चेत् अवश्यमेव जनानाम् अस्मत् शास्त्रेषु विश्वासः जागृयात्, वर्धेत च। अवगतमेव? एतदर्थं पाठालोचनस्य विविधसिद्धान्तानां परिपालनपूर्वकं ग्रन्थसम्पादनकार्याणि विधीयेरन्। तेन अस्मत्शास्त्राणि सुरक्षितानि अवश्यमेव जायेरन् इति मम विश्वासः अस्ति। इति उक्त्वा अहं धन्यवादं ज्ञापयित्वा स्वस्य वाणीं विरमामि। धन्यवादः।